Namaste devotees. Adya is one of the names of Mother Goddess Adishakti. In this video, I am going to chant a very powerful Mother Goddess Adya mantra. This mantra is taken from Brahmayamala and this mantra is told by Lord Brahma himself. By listening to this powerful mantra with devotion for 108 times, all fears will be destroyed. The fears include fear of death and fear of diseases. Kali dosha will be removed and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किंचित् कलौ युगे
अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि
मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे
अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि
मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि